संहितायाम द्वितीयम मंडलम तत्र प्रथमम सूक्तम प्रथमो मंत्र ओम त्वामग्ने द्योभिस्त्वमाशुषुक्षाणिस्त्वमद्भ्यस्त्वमश्मानस्परी त्वं वनेभ्यस्त्वमोषधीभ्यस्त्वं नृणां नृपते जायसे शुचिः द्वितीयो मंत्र ओम तवाग्ने होत्रम तव पोत्रम ऋत्वीयम तव नेष्ट्रम त्वमग्निद्रितायतः तव प्रशास्त्रम त्वमध्वरीयसि ब्रह्मा चासि गृहपतेश्च नो दमे तृतीयो मंत्र ओम त्वमग्न इन्द्रो वृषभः सतामसि त्वं विष्णुरुरुगायो नमस्यः त्वं ब्रह्म रयिविद् ब्रह्मणस्पते त्वं विधर्तः सचसे पुरन्ध्या चतुर्थो मन्त्रः ओम् त्वमग्ने राजा वरुणो धृतव्रतस्त्वं मित्रो भवसि दस्म ईड्यः त्वमर्यमा सत्पतिर्यस्य सम्भुजम् त्वमंशो विदथे देवभाजयोः पञ्चमो मन्त्रः ओम् त्वमग्ने त्वष्टा विधते सुवीर्यम् तवग्नावो मित्रमहः सजात्याम् त्वमाशु हेमा रर्षे स्वश्व्यम् त्वम् नराम् शर्धो असि पुरुवसुः षष्ठो मन्त्रः ओम् त्वमग्ने रुद्रो असुरो महो दिवस्त्वम् शर्धो मारुतम् पृक्ष ईशिषे त्वम् वातैररुणैर्यासि शङ्गवस्त्वम् पूषा विधतः पासिनोत्मना सप्तमो मन्त्रः ओम् त्वमग्ने द्रविणोदारङ्कृते त्वम् देवः सविता रत्नधा असि त्वम् भगो नृपते वस्व ईशिषे त्वम् पायुर्दमे यस्ते विधत् अष्टमो मन्त्रः ओम् त्वामग्ने दम आविष्पतिम् विशस्त्वम् राजानम् सुविदत्र मृजते त्वम् विश्वानि स्वनी कपत्यसे त्वम् सहस्राणि शतादश प्रति नवमो मन्त्रः ओम् त्वामग्ने पितरमिष्टिभिर्नरस्त्वम् भ्रात्राय शम्यातनूरुचाम् त्वम् पुत्रो भवसि यस्ते विधत् त्वम् सखा सुषेव पास्याधृशः दशमो मन्त्रः ओम् त्वमग्नरिभुराके नमस्यस्त्वम् वाजस्य क्षुमतो राय ईशिषे त्वम् विभास्यनु दक्षिदावने त्वम् विशिक्षु रसि यज्ञमातनिः ग्यारहवां मन्त्र ओम् त्वमग्ने आदितिर्देवदाशुषे त्वम् होत्रा भारती वर्धसे गिरा त्वमिळाशत हिमासि दक्षसे त्वम् वृत्रः वसुपते सरस्वती बारहवां मन्त्र ओम् त्वमग्ने सुभृत उत्तमम् वयस्तव स्पार्शे वर्ण आसन्दृशि श्रियः त्वम् वाजः प्रतरणो बृहन्नसि त्वम् रयिर्बहुलो विश्वतः स्पृथुः त्रयोदशो मन्त्रः ओम् त्वामग्न आदित्यास आस्यम् त्वाम् जिह्वाम् शुचयश्चक्रिरे कवे त्वाम् रातिषाचो अध्वरेषु षष्टिरे त्वे देवा हविरदन्त्याहुतम् चौदवां मन्त्र ओम् त्वे अग्ने विश्वे अमृतासो अद्रुह आसा देवा हविरदन्त्याहुतम् त्वया मर्ता स स्वदन्त आसुतिम् त्वम् गर्भो विरुधाम् जज्ञिषे शुचिः
पंद्रहवां मंत्र ओम त्वं तान् संच प्रतिचासि मज्मनाग्ने सुजात प्रच देव ऋच्यसे प्रिक्षो यदत्र महिना विते भुव धनुद्या वा पृथिवी रोदसी उभे सोलहवां मंत्र ओम ये स्तोत्रिभ्यो गो अग्रामश्वपेश स मग्ने रातिमुपसृजन्ति सूरय अस्मै च तांश्च प्रहिने शिवस्य आ बृहद्वदेम विदथे सुवीराः अथ द्वितीये मण्डले द्वितीयम् सूक्तम् प्रथमो मन्त्रः ओम यज्ञेन वर्धत जात वेद स मग्निम् यजध्वम् हविषातना गिरा समिधानम् सुप्रयसम् स्वर्णरम् जुक्षाम् होतारम् विजनेषु दूर्षदम् द्वितीयो मन्त्रः ओम अभित्वा नक्तिरुषसो ववाशिरेग्ने वत्सं न स्वसरेषु धेनवः दिव इवेदरतिर्मानुषायुगा क्षपो भासि पुरुवार संयतः तृतीयो मन्त्रः ओम तं देवा बुध्ने रजसः सुदंससम् देवस्पृथिव्यो रतिम् येरिरे रथमिव वेद्यम् शुक्रशोचिष मग्नेम् मित्रम् न क्षितिषो प्रशंस्यम् चतुर्थो मन्त्रः ओम् तमुक्षमाणम् रजसीस्व आदमे चन्द्रमिव सुरुचम् ह्वार आदधुः पृष्ण्याः पतरम् चितयन्तमक्षभि पाथो न पायुम् जनसी उभे अनु पञ्चमो मन्त्रः ओम् सहोता विश्वम् परिभूत्वध्वरम् तमुहव्यैर्मनुषरीजते गिरा हिरिषिप्रो वृधसाना सुजर्भुरत् द्यौर्नस्त्रिभिश्चितयद् रोदसी अनु षष्ठो मन्त्रः ओम सनो रे वत्समिधानः स्वस्तये सन्ददस्वान्दयिमस्मासु दीदिः आनः कृणुष्व सुविताय रोदसी अग्ने हव्या मनुषो देववीतये सप्तमो मन्त्रः ओम दानो अग्ने बृहतो दाहसहस्रेणो दुरो न वाजम् श्रुत्या अपावृधि प्राचीद्या वा पृथिवी ब्रह्मणाकृधि स्वर्ण शुक्र मुषसो विदिद्युतुः अष्टमो मन्त्रः ओम् स इधान उषसो राम्या अनु स्वर्ण दीदे दरुषेण भानुना होत्राभिरग्निर् मनुषः स्वध्वरो राजा विशा मतिथिश्चारुरायवे नवमो मन्त्रः ओम् एवा नो अग्ने अमृतेषु पूर्व्य धीष्पीपाय बृहद्दिवेषु मानुषा दुहानाधेनुर्वृजनेषु कारवे मनाशतिनम् पुरुरूपमिषणि दशमो मन्त्रः ओम् वयमग्ने अर्वता वासुवीर्यम् ब्रह्मणा वाचितये मा जना अति अस्माकम् द्युम्नमधिपञ्च कृष्टिषूच्चा स्वर्ण शुशुचित दुष्टरम् यारव मन्त्र ओम् स नो बोधिसहस्य प्रशंस्यो यस्मिन् सुजाता इषयन्त सूरयः यमग्ने यज्ञमुपयन्ति वाजिनो नित्येतोके दीदिवंसं स्वेदमे बारवा मन्त्र ओम् उभयासो जात वेदः श्यामते स्तोतारो अग्ने सूरयश्च शर्मणि वस्वो राय
पुरुषचन्द्रस्य भूयस प्रजावतः स्वपत्यस्य शग्धिनः। त्रयोदशो मन्त्रः ॐ ये स्तोत्रिभ्यो गो अग्रामश्वपेशस मग्ने रातिमुपसृजन्ति सूरयः अस्मै च तांश्च प्रहिने शिवस्य आ बृहद्वदेम विदथे सुवीराः। अथ द्वितीये मण्डले तृतीयम् सूक्तम्। प्रथमो मन्त्रः ॐ समिद्धो अग्निर्निहितः पृथिव्याम् प्रत्यम् विश्वानि भुवनान्यस्तात् होतापावकः प्रदिवः सुमेधा देवो देवान् यजत्वाग्निरर्हन्। द्वितीयो मन्त्रः ॐ नराशंसः प्रतिधामान्यै जन् तिस्रो दिवः प्रतिमह्नास्वर्चिः घृतपृषा मनसा हव्यमुन्दन् मूर्धन् यज्ञस्य समनक्तु देवान्। तृतीयो मन्त्रः ॐ ईळितो अग्ने मनसा नो अर्हन् देवान् यक्षी मानुषात् पूर्वो अद्य स आवह मरुताम् शर्धो अच्युत मिन्द्रम् नरो बर्हिषदम् यजध्वम्। चतुर्थो मन्त्रः ॐ देवम् बर्हिर्वर्धमानम् सुवीरम् तीर्णम् राये सुभरम् वेद्यस्याम् घृतेनाक्तम् वसवासीदतेदम् विश्वे देवा आदित्या यज्ञियासः। पञ्चमो मन्त्रः ॐ विश्रयन्तामुर्वियाहूयमाना द्वारो देवीः सुप्रायणा नमोभिः व्यचस्वतीर्विप्रथन्तामजुर्या वर्णम् पुनान यशसं सुवीरम्। षष्ठो मन्त्रः ॐ साध्वपांसि सनता न उक्षिते उषासा नक्ता वये वरण्विते तन्तुम् ततम् संवयन्ति समीचि यज्ञस्य पेशः सुदुघे पयस्वती। सप्तमो मन्त्रः ॐ दैव्या होतारा प्रथमा विदुष्टर ऋजुयक्षतः समृता वपुष्टरा देवान् यजन्ता वृतुथा समञ्जतो नाभा पृथिव्या अधिसानुश्रोत्रिषु। अष्टमो मन्त्रः ॐ सरस्वती साधयन्ती धियम् न इळा देवी भारती विश्वतूर्तिः तिस्रो देवी स्वधया बर्हिरेद मच्छिद्रम् पान्तु शरणम् निषद्य। नवमो मन्त्रः ॐ पिशङ्गरूपः सुभरो वयोधा सृष्टिवीरो जायते देवकामः प्रजाम् त्वष्टा विश्यतु नाभिमस्मे अथा देवानामप्येतु पाथः। दशमो मन्त्रः ॐ वनस्पतिरवसृजन्नुपस्था दग्निर्हविः सुदयाति प्रधीभिः त्रिधा समक्तम् नयतु प्रजानन् देवेभ्यो दैव्य शमितोपहव्यम्। ग्यारहवा मन्त्र ॐ घृतम् मिमिक्षे घृतमस्य योनिर्घृते श्रितो घृतम् वस्य धाम अनुष्वधमावहमादयस्व स्वाहा कृतम् वृषभवक्षिहव्यम्। अथ द्वितीये मण्डले चतुर्थम् सूक्तम्। प्रथमो मन्त्रः ॐ हुवेवः सुद्योत्मानम् सुवृक्तिम् विषामग्निमतिथिम् सुप्रयसम् मित्र इव यो दिधिषाय्यो भूद् देव आदेवे जने जातवेदाः। द्वितीयो मन्त्रः
ओम इमं विधन्तो अपां सधस्ते द्विता दधुर्भृगवो विक्ष्वायो एष विश्वान्यभ्यस्तु भूम देवानामग्निरतिर्जीराश्व। तृतीयो मंत्र ओम अग्निम देवासो मानुषीषु विक्षु प्रियन्तु क्षेष्यन्तो न मित्रम् सदीदय दुषती दूर्म्या दक्षायो यो दास्वते दम आ। चतुर्थो मंत्र ओम अस्य रणवास्वस्येव पुष्टि संदृष्टिरस्य हियानस्य दक्षो वियो परिभ्रदोषधीषु जिह्वा मत्यो नरत्यो दोधवीति वारान्। पंचमो मंत्र ओम आयन मे अभ्वं वनद पनंतो शिभ्यो नामीमीत वर्णम सचित्रेण चिकिते रंसुभासा जुजुर्वायो मुहुरायु वाभूत। षष्ठो मंत्र ओम आयो वनाता त्रिषाणो न भाति वार्णपथारथ्येव स्वानीत कृष्णाध्वात पूरण्वश्चिकेत द्यौरिवस्मयमानो नमोभिः। सप्तमो मंत्र ओम स यो व्यस्थादभि दक्ष दुर्वीं पशुर्नैति स्वयुरगोपाः अग्निः शोचिष्म अत सान्युष्णन् कृष्ण व्यथीरस्वदयन्न भूम। अष्टमो मंत्र ओम नूते पूर्वस्या वसो अधीतौ तृतीये विदथे मन्मशंसी अस्मे अग्ने संयद्वीरं बृहन्तं क्षुमन्तं वाजं स्वपत्यं रयिन्दाः। नवमो मंत्र ओम त्वया यथा गृत्समदासो अग्ने गुहा वन्वन्त उपरा अभिष्योः सुवीरासो अभिमातिशाः स्मत्सूरिभ्यो गृणते तद्वयोधाः। अथ प्रथमे मण्डले पञ्चमं सूक्तम्। प्रथमो मन्त्रः ओम होता जनिष्ठचेतन पिता पितृभ्य ऊतये प्रयक्षैजेन्यं वसु सकेम वाजिनो यमम्। द्वितीयो मंत्र ओम आयस्मिन् सप्तरश्मयस्तता यज्ञस्य नेतरि मनुष्वत् दैव्यमष्टमम् पोता विश्वं तदिन्वति। तृतीयो मंत्र ओम दधन्वे वायदि मनु वोचद् ब्रह्माणि वेरु तत् परिविश्वानि काव्या नेमेश्चक्रमिवाभवत्। चतुर्थो मंत्र ओम साकम् हि शुचि नाशुचि प्रशास्ता क्रतुना जनि विद्वांस्य व्रता ध्रुवा वया इवानुरोहते। पंचमो मंत्र ओम ता अस्य वर्णमायुवो नेष्टो सचन्त धेनव कुवेत्रिसृभ्य आवरम् स्वसारो या इदम् ययोः। षष्ठो मंत्र ओम यदि मातुरुपस्वसा घृतम् भरन्त्यस्थित तासा मध्वर्युरागतौ यवो वृष्टिव मोदते। सप्तमो मंत्र ओम स्वः स्वायधायसे कृणुता मृत्विगृत्विजाम् स्तोमम् यज्ञम् चादरम् वने माररिमावयम्। अष्टमो मंत्र ओम यथा विद्वां अरंकरद् विश्वेभ्यो यजतेभ्यः अयमग्ने त्वे अपि यम यज्ञम् चक्रिमावयम्। अथ द्वितीये मण्डले षष्ठम् सूक्तम्। प्रथमो मंत्र
ओम इमाम मे अग्ने समिध मिमामुपसदं वने इमा उषु श्रुधि गिरा। द्वितीयो मंत्र ओम अयाते अग्ने विधे मूर्जो न पादश्वमिष्टे एना सूक्ते न सुजात। तृतीयो मंत्र ओम तन्त्वा गिर्भिर्गिर्वण सं द्रविणस्युं द्रविणोद सपर्येम सपर्यव। चतुर्थो मंत्र ओम सबोधि सूरिर्मघवा वसुपते वसुदावन युयोध्यस्मद् द्वेषांसि। पंचमो मंत्र ओम स नो वृष्टिम् दिवस्परि स नो वाजमनर्वाणम् स नः सहस्रिणीरिषः। षष्ठो मंत्र ओम ईळानायावस्य वे यविष्ठदूतनो गिरा यजिष्ठा होतरागहि। सप्तमो मंत्र ओम अंतर्यग्न ईयसे विद्वान् जन्मो भयाकवे दूतो जन्येव मेत्र्यः। अष्टमो मंत्र ओम स विद्वा आच पिप्रयो यक्षिचिकित्व आनुषक आचास्मिन् सत्सिबर्हिषि। अथ द्वितीये मंडले सप्तमं सूक्तम्। प्रथमो मंत्र ओम श्रेष्ठम यविष्ठ भारताग्ने द्युमन्तमाभर वसो पुरुस्प्रियं रयिं। द्वितीयो मंत्र ओम मानो अरातिरीशत देवस्य मर्त्यस्य च पर्षितस्या उत द्विषः। तृतीयो मंत्र ओम विश्वा उत त्वया वयम् धारा उदन्या इव अतिगाहे महिद्विषः। चतुर्थो मंत्र ओम शुचिः पावक वन्द्योग्ने बृहद् विरोचसे त्वं घृतेभिराहुतः। पंचमो मंत्र ओम त्वं नो असि भारताग्ने वशाभिरुक्षभिः अष्टापदीभिराहुतः। षष्ठो मंत्र ओम द्वन्नः सर्पिरासुतिः रत्नो होता वरेण्यः सहसास्पुत्रो अद्भुतः। अथ द्वितीये मंडले अष्टमं सूक्तम्। प्रथमो मंत्र ओम वाजयन्निवनूरथान् योगा अग्ने रूपस्तु हि यशस्तमस्य मेहुषः। द्वितीयो मंत्र ओम यः सुनीथो ददाशुषेस् दुर्यो जरयन्नरीम् चारु प्रतीक आहुतः। तृतीयो मंत्र ओम य उश्रियादमेष्वा दोषो शशि प्रशस्यते यस्य व्रतम् न मीयते। चतुर्थो मंत्र ओम आय स्वर्ण भानुना चित्रो विभात्यर्चिषा अयि जानो अजरैरभि। पंचमो मंत्र ओम अत्रिमनुस्वराज्य मग्निमुक्तानि वावृधो विश्वा अधिश्रियो दधे। षष्ठो मंत्र ओम अग्नेरिन्द्रस्य सोमस्य देवानामूतिभिर्वयम् अरिष्यन्तः सचे मह्यभिश्याम प्रीतन्यतः।